सदा बालरूपापि विघ्नाद्रि हन्त्रि पञ्चास्य मान्य विधीन्द्रादिमृग्य गणेशाभिधा मे विधत्ताम् श्रियम् कापि कल्याणमूर्ती न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षढा स्याहृदि द्योतते मे मुखान्निस्सरन्दि गिरश्चापि चित्रम् मयूराधिरूढम् महावाक्यगूढम् मनोहारि देहम् मह महीदेवदेवं महावेदभावं महादेवबालं महावेद भजे लोकपालम् ॐ शरवण भव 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 शरणम् यदा सन्निधानम् गदामानवागे धवाम्भोधिपारम् गदास्ते तथैव इति दिव्यञ्जयन् सिन्धुतीरे यास्ते तमीढे पवित्रम् पराशक्तिपुत्रम् यथाभ्येस्तरङ्गालयम् यान्दितुङ्ग तथैवापद सन्निधौ सेवता मे इति वोर्मि पङ्क्ति नृणाम् दर्शयन्तम् सदा भावये ऋक्सरोजे गुहन्तम् गिरौ मन्निवासे नरायेधिरूढ तदा पर्वदे सर्वधा तेऽधिरूढ इव ब्रुवम् गन्धशैलाधिरूढ स देवो मुदे मे सदा शम्मुखोऽस्तु ओम् शरवण भव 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 शरण भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तम् स्वभासा जनार्तिं जनार्तिम् हरन्दम् श्रयामो गुहन्तम् लसत् स्वर्णगेः सुमस्तोमसं छन्न मा समुद्यत् सहस्रार्कतुल्यप्रकाशम् सदा भावये कार्तिकेयम् सुरेशम् रणद्धम् स केव मञ्जुळेऽत्यन्त मे सदा मोददाम् स्कन्दते पादपत्ने ॐ शरवण भव शरवण भव शरवण भव शर भव शरवण भव शर भव शर भव शरण सुवर्णाभ दिव्या भरैर्भासमान क्वत्किङ्गििणी मेखलाशोभमान लसधेम कन्द ते दीप्यमाना पुडिन्देशकन्याघना भोगतुङ्गस्तनालिङ्गनासक्त काश्मीरराग नमस्याम्यहम् तारगारे तवोर स्वभक्तावने सर्वदा ुप्तदण्डान् स्वलीलाधृढान् निरस्ते भषुण्ठन् द्विषत्काल दण्ठन् हितेन्द्रारिषण्ठान् जगत्राणौण्ठान् सदादे प्रचण्ठान् श्रये बाहुद शरवण भव शरवण भव शरवण भव शरवण भव शरवण भव शर भव शरणम् सदा शारदा यदि स्युत् समुद्यन्त एव स्थिताश्चेत् स सदा पूर्णबिम्बा कलङ्कैश्च हीनास्तदा त्वन्मुखाना ब्रुवेस्कन्तसाम्यम् सुरं मन्दहासे सहंसानि चञ्जत् कडाक्षावलि भृङ्गसङ्गोज्ज्वलानि सुधास्यन्ति बिम्बाधराणि शसूनु तवालोगये षण्मुखाम् भोरुहाणि विशालेषु कर्णान्ददीर्घेष्वजस्रम् दयास्यन्दिषु द्वादश स्वीक्षणेषु मयिषत्तडाक्ष सकृत्पादितश्चित् भवेत्ते दयाशील काना महानि ॐ शरवण भव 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 शरण सुदाङ्गोद्भवो मेसि जीवेति षोढ जपन्मन्द्रमीशो मुदा जिघ्रतेय जगद्भारभृद्भ्यो जगन्नाथ तेभ्य किरीडोज्ज्वलेभ्यो नमो मस्तकेभ्य सुरत्रत्नकेयूरहाराभिरामश्चरकुण्डलश्री लसद्गण्ठभाग कटौ पीतवासत्तरे चारु शक्ति पुरारेस्तनूज इहायाहि दिहस्तौ प्रसार्य प्रसार्ययत्यादराचम् करे मातुरङ्गाल् समुत्पत्यतादम् श्रयन्दम् कुमारम् हराश्लिष्ट भजे बालमूर्तिम् ॐ शरवण भव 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 शरण कुमारेश सोनु गुह स्तन्द सेनापदे शक्तिपाणि मयूराधिरूढ पुळिन्दात्मजाकान्त भक्तार्तिहारि प्रभोत्तारकारे सदारक्ष मान्तुम् प्रशान्तेन्द्रिये नष्ट स ने विचेष्टे तपोद्गारि वक्त्रे भयोत्थम् विगात्रे प्रयाणोन्मुखे मय्यनाथे तथानि द्रुतम् मे दयालो भवाग्रे गुहत्वम् कृदान्तस्य दूतेषु चण्डेषु तोब दह चिण्डिभिण्डीति माम् तर्जयत्सु मयूरम् समारुह्य मम भैरिति त्वम् पाणिर्म हि शीर्थम् ॐ शरवण भव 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 शरणम् प्रणम्या पादयोस्ते पदित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् नव क्षमोऽहम् तदानीम् कृभाभ्ये न काले मनागव्युपेक्षा सहस्रान्धभोक्ता त्वया शूर नाम हदस्तारग सिंहवक्त्रश्च दैत्य ममान्दर्हृदिस्थम् मन क्लेशमेकम् न हंसि प्रभो किम् करोमि त्वयामि अहम् सर्वदा दुःखभारावसन्नु भवान् दीनबन्धुस्त्वदन्यम् न याचि भवद्भक्तिरोधम् सदा क्लुप्त बाधम् नाशयो मा ॐ शरवण भव शरवण भव शरवण भव शरवण भव शरवण भव शरवण भव शर भव शरण अपस्मारकुष्ठक्षयार्ष प्रवेह जरोन्माद गुल्मादि रोगामहान्द पिशाचाश्च सर्वे भवत्पत् भूतम् विलोक्य क्षणातारगारे द्रवन्ति दृशि स्तन्दमूर्ति श्रुतौ स्तन्दकीर्तिर्मुखे मे पवित्रं सदा तच्छरित्रम् करे तस्य कृत्यम् वपुस्तस्य भृत्यं गुहे सन्दुलीन ममाशेष मुनीनामुदावो नृणाम् भक्तिभाजामभीष्ट प्रदा सन्धि सर्वत्र देव नृणामन्ध्यजानामपि स्वार्थदानि गुहादेव मन्यम् न जाने न जाने ओ शरवण भव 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 शरण कलत्रं सुदा बन्धुवर्गः पशुव नरो वाधनारि गृहे मदीया यजन्दे न मन्द स्तुवन्दो भवन्दं स्मरन्दश्च ये सर्वे कुमारा मृगापक्षिणोदंशकाये च दुष्ट तथा व्याधयो बाधगाये मदंशे भवश्चि तीक्ष्णाग्रभिन्ना सु दूरे विनश्यन्तु ते चूर्णित त्रौञ्च शैला च स्वपुत्रापराधम् किम् देवसेनाधिनाथ अहं चादिबालो बालो भवान् लोकतात क्षमस्वापराधम् समस्तम् महेश ॐ शरवण भव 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 शरणम् नम केकिने शक्तये चाभितुभ्यम् नमच्छागतुभ्यम् नमः कुक्कुडाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं नमस्कन्दमूर्ते पुनस्ते नमोऽस्तु जयानन्दभूमन् जया जयामोघकीर्ति जया जयानन्द सिन्धो जयाशेषबन्धो जय त्वम् सदा युक्ति सूनु भुजङ्गाख्यवृत्तेन तृप्तम् पठेद्भक्तियुक्तो गुहम् सम्प्रणम्य सपुत्रान् पळत्रम् धनम् दीर्घमायुर्लभेत् स्कन्दसायुज्य मन्देच्छ मर्त्या ॐ शरवण भव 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 शरणम् शरवण भव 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 शरणम् शरवण भव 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 शरणम्